का तुराज्ञया प्राप्यते फलम्। कर्म किं परम् कर्म तज्जडम् कृतिमहोदधौ पतनकारणम् फलमशाश्वतम् गतिनिरोधकम् ईश्वरार्पितम् नेच्छया कृतम् चित्तशोधकम् मुक्तिसाधकम् कायवाङ्मनः कार्यमुत्तमम् पूजनम् जप चिन्तनम् क्रमात् जगत ईशधीयुक्तसेवनम् अष्टमूर्तिभृद्देवपूजनम् उत्तमस्तवादुच्चमन्दतः चित्तजम् जप ध्यानमुत्तमम् आज्यधारया स्रोतसा समम् सरलचिन्तनम् विरलतः परम् भेदभावना सोऽहमित्यसौ भावनाभिधा पावनीमता भावशून्य सद्भावसुस्थितिः भावनाबलात् भक्तिरुत्तमा हृत्स्थले मनः स्वस्थता क्रिया भक्तियोगबोधाश्च निश्चितम् वायुरोधना लीयते मनः जालपक्षिवद्रोधसाधनम् चित्तवायवश्चित्क्रियायुताः शाखयोर्द्वयी शक्तिमूलका लयविनाशने उभयरोधने लयगतम् पुनर्भवति नोऽमृतम् प्राणबन्धना लीनमानसम् एकचिन्तना नाशमेत्यरः नष्टमानसोत्कृष्टयोगिनः कृत्यमस्ति किम् स्वस्थितिम् यतः दृश्यवारितम् चित्तमात्मनः चित्त्वदर्शनम् तत्त्वदर्शनम् मानसम् तु किम् मार्गणे कृते नैव मानसम् मार्ग आर्जवात् वृत्तयस्त्वहम् वृत्तिमाश्रिताः वृत्तयो मनो विद्यहम् मनः अहमयम् कुतो भवति चिन्वतः ऐपतत्यहम् निजविचारणम् अहमिनाशभाज्यहमहन्तया स्फुरति हृत्स्वयम् परमपूर्णसत् इदमहम् पदाभिख्यमन्वहम् अहमिलीनके जलयसत्तया विग्रहेन्द्रिय प्राणधीतमः नाहमेकसत् तज्जडम् ह्यसत् सत्त्वभासिका चित्त्ववेतरा सत्तया हि चित्तया ह्यहम् ईशजीवयोर्वेषधीभिदा सत्स्वभावतो वस्तु केवलम् वेष अनतः स्वात्मदर्शनम् ईशदर्शनम् स्वात्मरूपतः आत्मसंस्थितिः स्वात्मदर्शनम् आत्मनिर्द्वयादात्मनिष्ठता।